कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि। कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि।